य चन्द्रप्रभतीर्थङ्करभरभे वायदिव्यमहापुतरहं शर्कराभिषेकं करोमि न मूरते स्वाहम् उदकचन्दनतण्डुलपुष्पकै चरसु दीपसधूपपलार्घ्यकै धवलमङ्गलघानरवाङ्गुलै जिनगृहे जिनपकै दावला मंगला घानर बांगले जुनग्रे हूँ जुने भगई सरसे देवान हूँ सफलार भोगई दावला मंगला घानर बांगले जुनग्रे हूँ भगई सरसे खनत कनक संजात फालिकार तेर त्वषं राज्यार्थम जराजार तम्पापयम् यम ओम ब्रह्म ब्रह्म ले माय मराहम् देवादि देवाय चम्र ब्रुभ देर पंकरा देवादि विमह ृताभिषेकं करोमि नुमूरते स्वाहम् उदकचन्दनदेवादिवाय चन्द्रभृभुते दीपसधूपलार्घ्यकै सबलमङ्गलघानरवाङ्कुलै दिनगृहे जिननाथमहं निजे ॐ भ्रीं श्रीं क्लीमैमरहं देवादिदेवाय चन्द्रभ्रभुतीर्थङ्करभरमजिनदेवायति विमहं जिरादिर्घ्यं निर्वपामि ते स्वाहम् शान्तिं शान्तिधारां शान्तिं शान्तिधारां विभृपुष्पाञ्जलं क्षिपेतुः शान्त्यं शान्तिधारां विवृभुष्पाञ्जलं क्षिपेतुः आकृस्त्वमर्तकैरसदृशं देवस्य सेवाकृतेः आकृस् त्वमर्तकैरसदृशं देवस्य सेवा कृतेः मत्त्वेते सयमेति तं क्षीराम्बुराशीर्ध्रुवम् इत्युद्गावितशङ्कनैर्बहुशुभैः क्षीरैर्तिनः स्नापये क्षीराबास्रुतनम् सुमेरुशिखरे क्षीराभिषेकाप्तये अक्रोस्त त्वममर्चकैरसदृशम् देवस्य सेवाकृतेहि मत्वेते सत्त्वेते स्वयमेतितं क्षीराम्बुराशीर्धुवम् इत्युद्घावितशङ्करैर्बहुशुभैः क्षीरैर्दिनप्रापये क्षीराब्दृतनं सुमे रुचिकरे क्षीराभिषेकाप्तये ॐ भ्रीं श्रीं क्ली मैमरहं देवादिदेवाय चन्द्रमृभुतैर्तङ्करपरमदिनदेवाय विमहापशुकरः देवाद क्षीराभिषेकं करोमि नुमूर्ते स्वाहम् उदकचन्दन तण्डुल उदकचन्दनतण्डुलपुष्पकै चरुसुदीपसधूपलार्घ्यकै धवलमङ्गलघानरवाङ्कुले जिनगृहे जिननाथमहं विजे ॐ ह्रीं श्रीं क्लीं ऐमरहं देवादिदेवाय चन्द्रमृतीर्थङ्करपरमदिनदेवाय विमहं जलादि अर्घ्यं निर्वपामि ते स्वाहं शान्त्यं शान्तिधारम् शान्त्यं शान्तिधारां विवर्पुष्पाञ्जलं क्षिपेतुः ॐ भ्रीं श्रीं क्लीं क्लीमैमरहं देवादिदेवाय देवाय दिव्यमहापवित्रतरः दद्याभिषेकं करोमि न मूरते स्वाहं पवित्रतरः दद्याभिषेकं करोमि नुमुरते स्वाहम् पवित्रतरहा दद्याभिषेकं करोमि नुमुरते स्वाहा उदकचन्दनतण्डुलपुष्पकै चरुसुदीपसधूपलार्घ्यकै धवलमङ्गलघानरवाङ्गुलै जिनगृहे जिननाथमहं निजे ॐ ह्रीं श्रीं क्लीं ऐ मरहं देवादिदेवाय चन्द्रप्रमुतीर्थङ्करपरमदिनदेवाय दिव्यमहन् जलादीर्घ्यं निर्वपामि ते स्वाहं शान्त्यं शान्तिधारां शान्तिं शान्तिधारां निमृपुष्पाञ्जलं क्षिपेतुः शान्त्यं शान्तिधारां निमृपुष्पाञ्जलं क्षिपेतुः ॐ नमो हरिहन्ताणं नमो सिद्धाणं नमो आयुर्याणं नमो उवध्यायाणम् नमो ये वसाहुनम ओम रिम रिम ले मई मरहम देवादि देवाय चंद्र प्रभु तीर्थंकर वरदे वै दिव्य महाव्रतहम क्षेत्र कलकत वरणादिषेकं करोमि नमोर्ते स्वाहा कुदक <laughs> चंदन तंडुल पुष्पकै चरुसु दीपसाधूपपलार्घ्यकै पा दवला मंगल धानरवांकले जिनग्रहे जिननाथमहम निजे ओम ब्रीम श्रीम क्ली मई मरहम देवादि देवाय चंद्र पुल बदीर तंगरा दिव्य दिन देवाय दिव्यमहान जलादि अर्ग्यम निर्वापामिते स्वाहम शांतियम शांतिधाराम देवरुष्पाम जलम चिपेतु ओम ब्रीम श्रीम क्ली मई मरहम देवादि देवाय चंद्र पुल बदीर तंगरा परम दिन देवाय दिव्यमहान पोतरहा कलकत्तोर ना भिषेकम करो मिनमुर्देश्वाहम पंत्रहाल्पतरणाभिषेक कौमी मुमूरते स्वाह उदक चंदन तंडुलपुष्पकसुदीप सधूपलाघिक धवल मंगलधनरवांगु जिनगृहे जिननाथमहम निजे ओं ह्रीं श्री क्लीं ऐमरह देवादिदेवाय चंद्रभ्रभुतीर्थंग्रम देवाय धुलादर्घ्यमृवादे स्वाहम शान्तिं शब्दारं विपुष्पाञ्चलं क्षिपेतु ॐ भ्रीं श्रीं ले मै मरहं धेवादिदेवाय चन्द्रप्रभुतीर्थङ्करपरमदिनधेवाय दिव्यमहापुरुतरः कषायाभिषेकं करोमि नुमुरते स्वाहम् उदकचन्दनतण्डुलपुष्पकै चरुसुदीपसधूपलार्गकै पा गमलमङ्गलगानरवाङ्गुलै जिनगृहे जिननाथमहं निजे ओम ब्रीम श्रीम क्लीम आय मराहम देवादि देवाय चंद्र प्रभुते इर्थं करा परमदिन देवाय दिव्यमहम दिलादेर ग्यम निर्वापामिते स्वाहम शांतियम संदाराम देवरुष्पां जलम चिपेतु ओम ब्रीम श्रीम क्लीम आय मराहम देवादि देवाय चंद्र प्रभुते इर्थं करा परमदिन देवाय दिव्यमहा पवित्रतरहा रक्तचंदना भिष्यकम करो मिनमुरते स्वाहम उदक चंदन तंडुपुष्पकसुदीप सधूप्यकै धवल मंगलघानरवांगु जिन गृह जिननाथमही मई अरहं देवादिदेवाय देवादि देवाय दिव्यमह जलादर्घ्यंप्वादे स्वाहम शां शातिदारापुष्पा जलम क्षिपेतु ओम ब्रीम श्रीम क्लीम आई मरहम देवादि देवायन देवा देवा चंद्र ब्रह्मदेव संगरा मरा मुझे न देवाइ देवी महाम देवा पवित्र तरह अष्टगंधा विशेषम करो मिनुमुरते स्वाहम अष्टगंधा विशेषम करो मिनुमुरते स्वाहम उदक चंदन तंडला पुष्प कई चरुसुदी पसाधु पापलार ग्यकई धवला मंगला घानर बांगुले जिनग्रहे जिनानाथमहम निजे ओम ब्रीम श्रीम क्लीम आई हम देवादि देवायन चन्द्रप्रभुतीर्थङ्करमहं जलादि अर्घ्यं निर्वपामिति स्वाहं शान्त्यं शान्तिधारं विवृपुष्पां जलं क्षिपेतु संशुद्ध्यशुद्ध्या परिहारशुद्ध्या कर्पूर्णचन्दैशतचन्दनेन दिनेन्द्रदैवं सरपुष्पहस्ति विलेपानं चारु करोमि भक्त्यां विलेपानं चारु करोमि भक्त्यां ओम ॐ क्रीं क्रीं क्लीं ऐं मरहम देवाज देवाय चंद्रप्रभु तीर्थंकर परव देवाय दिव्यम तन्दनाभिषेकं करोमिर्मुरते स्वाहाम अशोक रूक्षा सरपुष्परस्ते दिव्य तरिष्ठा वरवरमासनंच भामंडलमvnd विराज पत्रम सप्राते हार्याणि दिनेश्वराणाम सप्राते हार्याणि दिनेश्वराणाम ओम क्रीं क्रीं क्लीं ऐं मरहम देवादि देवाय चंद्रप्रभु पुष्पींकमी नुमूर् स्वाहा उदक चंदन सधूप सधूपलाघ्यकै धवल मंगलघानरवांगु जिनगृहे जिननाथमहम निजे ओं रीं श्री क्ली ईम देवा दिदेवाय चंद्रभ्रभतीर्थंकमजुन देवाय दिव्यमह जलादीर्घ्यम निर्वपा स्वाहा शान्त्यं शान्तिधारां शान्तिं शान्तिधारां निभृपुष्पाञ्जलं क्षिपेतु शान्त्यं शान्तिधारां निभृपुष्पाञ्जलं क्षिपेतु नमसिेभ्यः ॐ नमसिद्धेभ्यः ॐ नमसिद्धेभ्यः ॐ नमो हरिहन्ताढं नमो सिद्धाणं नमो आयरियाणं नमो उवज्रायाणं नमो लोये सौवसाहुणम् श्रीकण्डोद्भवगर्दमैसुरचिरैः कर्पूरचोर्णैर्भितैः सम्मिश्रैरतिगन्धिबीर्नादनदिकासारककोपादिभिः पातुभिः परिपूरितेना कलशैरन्तास्थितैर्हात्मनां शान्त्यार्थं महाशान्तिमन्त्रपठनैर्देवं जिनं स्नापये ॐ कर्पूर काश्मीरागरुमले जादिक्षोध्रुविव्यामिश्रै निर्णिक्तस्वर्णरिणुयमानकञ्ज किञ्झल्कपुञ्ज पिञ्जितर्जितविलासद्विलासिनी विलोललोचननीलनीरजलद जा परिपूरितैः परिपूरिता सन्धारितैर्विजिताधिग्द्विपदनगन्धैर् बन्धप्रबम्बव्रतां हतगादिबन्दं गन्धोधकैर्जनपतिं स्नापयामि शान्त्ये ॐ ह्रीं श्रीं क्लीं ऐमरहं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं झं ज्वी शीं श्री श्री द्राम द्रें द्रें द्रा द्रीम द्रावे द्राव अर्हते भगवते श्रीमते ओम ब्रीं क्रोम परम पूज्य समस्ताचार्योपाध्यसर दे साधुगण देश सीहा स्मरणीय परम पूज्य जगद्गुकर्मयोगी स्वस्ति श्रीचारुद्टारक स्वामजोराम देश रेवते नक्षत्रात परम पूज्य जगद्गुस्वस्ति श्रीअभिनवचारुद्यभट्टारकम स्वामजराम देश सिंह पश्चिनक्षत्रतामेषा राशूरां देहस्तिहाम्बस्य समस्ताश्रावकाश्राविकानां पापं कण्डकण्डा हन हन दह दह पच पच पाचाय पाचाय कुटकुटशीघ्रशीघ्रम् अर्हं झं ज्वीं क्षेमं सहं झं वं वह पह अहं क्षां क्षीं क्षौं क्षैं क्षैं क्षौं क्षौं क्षं क्षहां क्षीं ब्रां ह्रीं रों रैं रैं ह्रौं रौं रं ब्रीम द्रा द्रावे द्रावे नमो नमोर्हते भगवते श्रीमते परम पूज्य समस्त आचार्य उपाध्याय सरसाधुण्य प्रातस्मरणीय परम पूज्य पूूज्य जगद्गुकर्मयोगी स्वस्ति श्रीचार्टट्टाकस्वामीनाम दे देश रेबते नक्षत्रजात परम पूज्य पूूज्य जगदगुर स्वस्ति श्रीअव चार्कभट्टाक महास्वामजीनाम देश परम पूज्य समस्त भट्टारक भट्टाकवामजूनाम देश सी श्रावका समस्ताश्रावकाश्राविना ಶ್ರೀರಸ್ ಸಿದ್ಧಿರಸ್ತು ವೃದ್ಧಿರಸ್ಟಿರಸ್ತು ಶಾಂತಿರಸ್ತು ಕಾಂತಿರಸ್ತು ಕಲ್ಯಾಣಮಸ್ತು ಸ್ವಾಹಂ ओम निखिल भवन भवन मंगले भूत जनपद सवन समय संप्राप्त भरम अभिनव कर्पूर काला गुरु कुमकुम हरिचंदनाद्रिने का सुगंधि बंदर गंध द्रव्य सांबर संबंध बंदर मिल दिगंतराल व्याप्त सौरभातिशया समाकृष्ट समद समाज कपोल तल विगलिता मद मुदिता मधुकर निकर परमेश्वर മാത്ര പവിത്രേ ഭൂത ഭഗവതിദം ഗന്ധോദക്കാധാരർഷമ ശേഷമർഹ നിബന്ധനം പരം പൂജ്യ സമസ്ത ആചാര്യ ഉപാധ്യസരസാധുകരം പൂജ്യ മുനിഷ്ണൂരാഗര മുനിമാജനം ദേസിഹ പരം പൂജ്യ മുനിഷ്ണൂരാദയസാഗര മുനിമാരാജനം ദേസിഹ परम पूूज्याुरा शिवमतिमाताजूदेश परम पूज्य हरिकाशनुद निर्मल मताजूंह परम पूूज्या आरिकाशनुरा विपुल मताजूदेशे सिया परम पूज्य मरिकाश्नुरा विमुक्त मतजनाम देश परम पूज्य क्षुलकाशनुरा സുമതസര മഹാരാജനം ദേസിയാ പരം പൂജ്യക്ഷുൽകൃണുവണ്യസര മഹാരാജനം ദേസ്യാഹ്യാഹം പരം പൂജ്യക്ഷുൽക്കൃണോദു ശുദ്ധമതിമാതാജ് ദേസിയാ പരമ്പൂജ്യക്ഷുൽക്കൃണോദ അമർജതിമാതജനം പരമപൂജ്യക്ഷുൽകൃണു വിശാൽമതിമാതാജ് ദേസ്യഹം प्रातस्मरणीय परम पूज्य कर्मयोगी स्वस्ति भट्टारकुम स्वामजनाम देशियाहां रेवते नक्षत्र जात सिया परम पूज्य जगद्दुर स्वस्ति श्रेअभिन नवचारभटारकुम स्वामजनाम देश परमूज्य समस्त भट्टारक स्वांजनाम देशियाहां अश्विनी नक्षत्र मेषाराशमान्य पूछा देशियाहां अश्विनी नक्षत्रे पाद मेषारश चैत आगमान्य अषाढ़ नक्षत्र धैमराम देश नराद नक्षत्र के पिने में नाम देश हैं नक्षत्र दामे शराशलोक कुमाराम देश हैं नक्षत्र दा खाविया नाम देश कुमारी कार्य नाम देश त्रिशंक दे ना यस नाम देश हैं चन्नराय पट्टन दा यस नाम देश सिखा तस्वीर श्रवण नाम श्रद्धा प्रहास नाम देश सिखा तस्वीर मैसूरीना एंडी वसुपालांदे सिंह तसुटुम सिंह श्रवण बेड़गदा एसटे मंजराज श्रीमती जीवरत्न नामदे सिंह तसुटुम सिंह हरिद्वारदा संजय नामदे सिंह तसुटुम नाम सिंह सुदर्शन समस्त श्रावका श्राविकानां शांतिम करोतो कांतिम अविश करोतो तो। कल्याणम प्राद करोतो सौभाग्यम संतानतो आरोग्यम तानतो सम्पदं सम्पादयतु विपदमवसाधयतु यशो विकासयतु मनः प्रसादयतु आयुर्द्रागयतु श्रेयं श्लाघयतु शुद्धिं विशुद्धयतु बुद्धिं विवर्धयतु श्रेयः पुस्नतु प्रत्यावयम् उश्नतु अनाभिमतं निवारयतु मनोरथं परिपूरयतु परमोत्सवकारणमिदं परममङ्गलमिदं परमपावनमिदम् स्वस्तस्तुस्वस्तस्तु नींश्रियाऊस नम ओम नमो अरहते भगवते श्रीमते त्रैलोक्यनाथय घाति कर्म विनाशनाय अष्ट प्राति सहितायं चतस्त्रिशदेता अनतर्शन ज्ञानवीर सुखात्मकाय अषदरिताय पंचमहाल्याणसंपूर्णा नम समन्विताय दश विशेषण संयुक्ताय देवादिदेवाय धर्मचक्रधीश्वराय धर्मोपदेशनक शमरवैरोचनाच्युतेन्द्राप्रभृतिन्द्रशतेन मेरुगिरिशिखरशिखरे भूतपाण्डुकाशिलातलेन गन्धोदकापरिपूरितनेका विचित्रमणिमयमङ्गलकलशर्भिषिक्तमिदानीमहं त्रैलोकेश्वरमर्हत्परमेष्टिनभिषेचयामि हं झं ज्वीं क्षीमं सह द्रां द्रीं ऐं अरहं ब्रीं क्लीं ब्लों द्रां द्रीं द्रावय द्राव्य स्वाहा नमो नमोर्हते भगवते श्रीमत्पाशुतीर्थंकराय श्रीचंद्रप्रभुतीर्थंक परमजन देवाय नमः प्रभा मंडल मंडिताय बुद्धाय परमात्मने परम सुखाय त्रिलोक महिताय अनंत संसार चक्र परमसुखा अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय അനന്തസുഖാ സിദ്ധാ ബുദ്ധാകശംകാരം സത്യജ്ഞാനായ സത്യഭ്രമണേ ധരണേന്ദ്രപണാമണ്ഡലമണ്ഡിതായം ഉപസർഗവിനശനായ ഘാതികർമാകരായ അജരായ അമുരാ ഭുവായം പരം പൂജ്യ സമസ്ത ആചാര്യ ഉപദേശ്രസാദേഹ പരം പൂജ്യ മുനിശ്രീനോരായസാഗര മുനിമഹാരാജനം ദേസ്യഹാൻ പരം പൂജ്യ മുനിശ്രീണോരായൻ ഉദയസാഗര മുനിമഹാരാജനം ദേസ്യഹൻ പരം പൂജ്യ ആരി കാശ്രോരാജ ശിവമതിമാതാജനം ദേസ്യഹന് परम पूूज्या आरिकाश्नो राधु निर्मलमती मताजनाम देश्य परम पूज्या आरिकाश्नो राधु विपुलमती मताजनाम परम पूज्य आरिकाश्नोराधु विमुक्तमती मताजनाम देश परम पूज्य क्षुलकाश्नो सागर महाराज नाम देश परम पूज्या क्षुल्लूर्द सुपण्य सागर महाराज महाराजान देश्य परम पूज्या क्षुल्लिकाश्नोद शुद्धमती महाजनाम देश परम पूज्या क्षुलिकाश्न अमरजुतिमाताजना परम पूूज्या क्षुल्लिकाश्नुरा विशालती प्रातः देशस्मरणीय परम पूज्य पूूज्य जगद्दुर कर्मयोगी स्वस्ति श्रीचारुगदारक महास्वामजराम देश रेबते नक्षत्र जात सिया परम पूूज्य जगदगुर स्वस्थ श्रीअभिननम चार्गदारक महास्वामजरा देश्यं परम पूज्या समस्ता भट्टाकथामंजना അശ്വിനക്ഷത്രം മീഷാരാ ശുഭമേശ്യ പൂജാം ദേസിയശ്ശി നക്ഷത്ര എരടനേ പാദദ മീഷാര ചൈത്യ ആഗമനം ദേ സിയാഹ്ഹാഹ്ഹാഹ പൂർവാഷാഢനക്ഷം ദേസിയാമയം ദേശയക്ഷത്രം രാലോകുമാരം ദേ സിഹ്ഹാഹ മൃഗശിരനക്ഷത്രാവുമാരികം ദേ സിഹാഹ ദൃശ്യുജ് ദേസിയ സുദർശനം ദേസ്യവണബുദ ശ്രദ്ധപ്രഹർഷം ദേസ്യഹാഹത്തു കുടുംബം സിഹാഹ മൈസൂരിന എൻ ഡി വസുപേസ്യഹാഹത്തുടുംബ സിഹാഹ ശ്രവണബളഗുള എസ് ടി മന്ദരാജ് ശ്രീമതി ജീവരത്ന मञ्जराजनाम् दियसिहा तस्य कुटुम्बस्य हरिद्वारदा श्रीसञ्जयिनां देयसिहात्सकुटुम्बसिन्द्रपटदा हरिहन्तनां देयसिहा तसुटुम्बसिहं समस्ता श्राविकानां मृत्युं हन्तुकामं रतिकामं भलिकामं क्रोधं पापं वैरं वायधारणम् अग्निमयं सर्वशत्रुभयं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचोरभयं सरदुष्टभयं सरसर्पभयं सरश्चिकाभयं सर्वग्रहभयं सर्वदोषं सर्वव्याधिं सर्वामरं सर्वपरमन्त्रं सर्वात्मघातं सर्वपरघातं सरकुक्षिरोगं सरशूलरोगं सर्वाक्षिरोगं सरशिरोरोगं सरज्वरारोगं सरनरमारीं सर्वगज मारिं सर्वाश्वमारिं सर्वगोमारिं सरमहिष मारिं सर्वजामारिं स्यमारीं सरधान्यमारीं सरक्षमारीं सरघुल्ममारिं सरपत्रमारीं सरपुष्पमारीं सरफलमारिं सर्वराष्ट्रमारीं सर्वधेशमारिं सर्वविषं हारिं सर्वक्रूररोगभयवेतलशाकिनि ढागिनिभयं सर्ववेदनीयं सर्वमोहनीयं सर्वापस्मारं सरदुर्भगम् ॐ सुदर्शनमहाराजचक्रविक्रम सत्त्वतेजवलश्चौर्यविरुशं कुरु कुरु स्वभोव्यानन्दनं स्वभोव्यानन्दनं स्वर्गोकुलानन्दनं सर्वग्रामनगरकेडकर्भटमडम्बपुत्तन द्रोणमुखाजनानन्दं कुरुकुरुत् सर्वलोकात् सर्वदेशात् सुरशं कुरुकुरु सर्वानन्दं कुरु कुरु दुःखं हन हन दह दह पच पच पाचाय पाचाय कुटकुट शीघ्रशीघ्रं सुरशमुनाय हों पट् स्वाहा यत्सुकं त्रिशु लोकेशुव्याधिवसरवर्जितम् अभयं क्षेमामरोग्यं स्वस्तिरस्तु विधयते कल्याणमस्तु कमलाभिमुखे सुधास्तु समृद्धिरस्तु आरोग्यमस्वाभिमतार्थपलाप्तिरस्तु भद्रं तवास्तु जिनपुङ्गवभक्तिरस्तु श्रीमज्जैन जनार्जितप्रकटिता सद्धर्मामृतचन्द्रशुश्रुतकरो लावण्यरत्नाकराः मोक्षद्वारकवाटपाडनपटुहाप्राध्यानरत्नाकराः भौमा भूरिगुणाकरो विजयते योगीन्द्ररत्नाकराः मुक्तिश्रेवनिताकरोदकमिदं पुण्याङ्कुरोत्पादकं धाघेन्द्र त्रिदशीन्द्रचक्रपदवीराज्याभिषेकोदकं सत्सज्ञानचरित्रदर्शनसंसारसम्पादकम् कीर्तिश्रीजयसाधकं तव जिनस्नानस्य गन्धोदकम् नेत्रद्वन्द्वरुज गात्रं पवित्रेकरं वातोत्पित्तकपादिदोषरहितं गात्रं च सूत्रं भवेत् कामालाक्षयकुष्ठरोगविषमग्रहाक्षयां करेन्द्रपादयुगलस्नानस्य गन्धोदकम् ॐ नमो अर्हते भगव मा दिव्य तेज मूर्ति नम श्री तीर्थंकर श्रीचंद्रनाथतीर्थंकमजन देवाय नेमिनाथ तीर्थंकर श्रीनेमिनाथतीर्थंकमजन देवाय सर्वाणेक्ष पाप प्रणाशनाय विघ्न विनाशनाय सर्वगोपसर्ग विनाशनाय सर्वरकृत क्षुद्रभद्र विनाशनाय विनाशनाय ओ ह्रा ह्रीं रूं नृ परम पूज्य समस्त आचार्य उपाध्यय सरसाधुगण प्रातः स्मरणीय परम पूज्य पूूज्य जगद्गुकर्मयोगी स्वस्ति श्रीचारुगदारगम स्वामजीना देश्य रेबते नक्षत्र जात परम पूज्य जगद्दुर स्वस्ति श्रीअभिनवचारुद्दारगम स्वामजनाम परम पूज्य समस्त भट्टारक स्वामजुनाम देश समस्ता श्रावक शांति कुर कुर तुष्टिं कुरु कुरु पुष्टिं कुरु नमः स्वाहा सम्पूजकानां प्रदेपालकानां नितीन्द्रसामान्यतपोदनानां देशस्य राष्ट्रस्य पुरस्य राज्ञान् करोतु शान्तिं भगवान् जिनीन्द्रान् करोतु शान्तिं भगवान् जिनेन्द्रां क्षेमं सर्वप्रजाननं प्रबुधुलवां धार्मिको भूमिपालां काले काले च समे गर्षित मागवा व्याधियो यांतनाशनम दुर्वेक्षम चोर मारेक्षणम अपिदगता मोस्ममो मौ जीवलोके जैनेंद्रम धर्मचक्रं प्रभवतो ततम सरसोक्य प्रदाय प्रद्वस्वगादि कर्मणाः केवलज्ञान भास्करः कुर्वन्तु जगतः शान्तिमृषभाद्य जिनेश्वराः कुर्वन्तु ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः मङ्गलं भुयातुः नमो अरिहन्ताणं नमो सेदाणं नमो आयुर्याणं नमो वज्रायाणं नम लोये सवसाहुणम् झलगन्धक्षत पुष्पाचरोदेपदोपां जलगन्धक्षत पुष्पाचरोदेपदोपां फलगळतन्देन जिनऋगे अर्घ्यवमाढेनां देना जिनऋगे अर्घ्यवमाढीनाम् ॐ श्रीं क्लीं ऐमरहम् देवादिदेवाय चंद्रभ्रुभुतीर्थंकमजुन देवाय दिव्यम शातिमेब्यो दिव्यम जलाद्यम निर्वपा ते स्वाह शां शांतिधारा देवृपुष्पातर क्षिपेतु उदक चंदन पुष्पकै चल सुदीप सधूप्यकल मंगल घानंगकुले जिन गृहे जिननाथमहजे ओं श्री क्लीं ऐमरह वृषभादिमीर चतुर्विशतीर्थंकपरभजदेवाय दिव्य महां जलाद्यम निर्वपा